श्री गणेश श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरत्तमोदकं सदा विमुक्तिसाधकं कलादरावतंसकं विलासिलोकरक्षकम् हनायकैकनायकं विनाशिते बदैत्यकं न ताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं न वोदितर्कबास्वरं न मत्सुरारिनिर्जरं न तादिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे बवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् किञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तमन्तकान्तकात्मजं अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं रुदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रं समाहितायुरष्ट्रभूतिमभ्युपैति सोचिरात् इति श्रीशङ्करभगवतः कृतौ श्रीगणेशपञ्चरत्नस्तोत्रं सम्पूर्णम्